గోత్రం మీ గోత్రము పేరు నక్షత్రము మనస్సులో స్మరించుకోండి. చెప్పండి. మమ కుటుంబస్య క్షేమః స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం మమ గృహే సర్వమంగళ కార్యాణి అనుకూల సిద్ధ్యర్థం మమ గృహే సకల శత్రు నివారణ సిద్ధ్యర్థం మమ గృహే సకల శోక నివారణ సిద్ధ్యర్థం మమ గృహే సకల భూత ప్రేత పిశాచి బాధ నివృత్తి సిద్ధ్యర్థం మమ గృహే సకల విషహరణ నివారణ సిద్ధ్యర్థం మమ గృహే సకల సంపత్కర సిద్ధ్యర్థం మమ గృహే సకల విద్యా ప్రాప్తి ద్వారా అఖండ ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం శ్రీ పద్మావతి నాయికాః సన్నిధౌ భగవత్ ఆరాధన అనంతరం కళ్యాణ మహోత్సవం ఆచార్య ముఖేన కరిష్యే ప్రథమతః నిర్విఘ్న పరిసమాప్తి అవాప్తి సిద్ధ్యర్థం విశ్వక్సేన ఆరాధనం కరిష్యే తతః స్థలశుద్ధి దేహశుద్ధి ఆత్మశుద్ధి ద్రవ్యశుద్ధి శుద్ధ్యర్థ శుద్ధ్యర్థం శుద్ధి పుణ్యాః వచనం కరిష్యే తదంగత్వేన శాంతి కళ్యాణ మహోత్సవం ఆచార్య ముఖేన కరిష్యే. అందరూ అమ్మవారిని ప్రార్థన చేయండి, కళ్యాణోత్సవం వీక్షించండి.
वयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। र्मर्षवाय श्रियरचाना अग्निरमृतो अभवत्पयोभिर्यदेनं द्यौरजनय सुरेताः नक्तोषा सा समानसा विरोपे द्वापये समेचे यावाक्षमा रुक्मो अन्तर्विभाद देवा अग्न्यन्धारयन् द्रविणोदाः विश्वारूपाणि प्रतिमुञ्चते कविप्रासावेद् भद्रं द्विपदे चतुष्पदे पिनाकमख्यत्सविता वरेण्यो न प्रयाणमुषसो विराजते सुपर्णासि गरुत्माग्रस्त्रवृत्ते शिराः गायत्रं चक्षुर्बृहद्रतं धरे पक्षौ स्तोमा आत्मा छन्दाग्नस्यङ्गानि यजोग्शिनामा सामदतनोर्वामदेव्यं यज्ञायज्ञयं पुच्छ धृष्ण्याः सभाः स्वपर्णासि गरुत्मान् दिवं गच्छ स्वः पदा विष्णोक्रमोऽसि सपत्नः गायत्र छन्द आरोह पृथिवी मनुविक्रामश्वा विष्णोक्रमस्यभिमातिहात्रेष्टो छन्द आरोह अन्तरिक्षमनुविक्रामस्व विष्णोक्रमस्यराति यतो हन्ता जागतं छन्द आरोह देवमनुविक्रामस्व विष्णोक्रमस्य शत्रो यतो हन्ता नष्टुभ छन्द आरोह दिशो न विक्रामस्व अक्रं ददग्निस्तनयं निवद्योक्षाम रेरेहद्वेरुधः समञ्जन् सद्यो जज्ञानो विहेमेद्धो अख्यदारोदसे बाणुनाभात्यन्तः अग्नेभ्यावर्त्यन्नभिमानि वर्तस्वायोषा वर्चसा प्रजया धनेन संन्यामेधया आर्या पोषेण अग्नेः अङ्गिरः सतन्ते सन्तावृतः सहस्रं द उपावृतः अधा पोषस्य पोषेण पुनर्न नष्टमाकृधे पुनर्न रयिमाकृधे पुनरोर्जानिवर्तस्व पुनरग्न इषायोषा पुनर्नः पाह्यग्नः सः
सहरय्या निवर्तस्वाग्नेपिन्वस्वधारया विश्वप्स्न्या विश्वतस्परे आत्वाहर्षमन्तरभूध्रुवस्तिष्ठावे चाचले विशस्त्वा सर्वा वाञ्छन्त्वमात्वद्राष्ट्रमधिग्रसत् उदुत्तमं वरुणपाशमस्मदवादमं विमध्यमग् श्राद्धायाम् अथा वयमादित्यं व्रजेतवानागसो अदितये स्यामाम् अग्रे बृहन्मुषसा मूर्धो अस्तान्निर्जगन्वान् तमसो ज्योतिषागात् अग्निर्भानुनारुषता स्वङ्गा जातो विश्वासद्वान्यप्राह अग्निशोचिषत्वसोरन्तरिक्षस धोताः वेदिषदते धरो न सत् वृषद्वारसद्रतसद्व्योमसदब्जा वोजारतजा अद्रिजारतं बृहत् सेदत्वं मातुरस्या उपस्थे विश्वान्यग्न वयुनानि विद्वान् मैनान् तपसामार्चिषाभिषोच अन्तरस्याग्नशुक्रज्योतिर्विभाहे अन्तरग्नरुचात्वमुखाय सदाने स्वे तस्यास्तग्नहरसातपञ्जातवेद शिवो भव शिवो भूत्वा मह्यमग्ने अथो ओसेद शिवास्त्वां शिवा कृत्वादिशः सर्वा संयोनिमिहासतः दिवस्परिप्रथमं जज्ञ अग्निरस्मद्वितीयं परे जातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्धानयेणञ्जरते स्वाधेः विद्माते अग्नेत्रधात्रयाणे विद्माते धाम बिभृता पुरुत्रा विद्माते नाम परमं गुहायद्विद्मातमुत्सै यथा आजगन्था समुद्रे त्वा नृमणा अप्सन्त ऋचक्षा येध दिवो अग्नौ धन् तृतीये त्वा रजसतस्थे वाग्नसमुपस्थे महिषा वर्धन् अक्रं ददग्न्यस्तनयं निवद्योक्षामा पेरेहद्वेरुधः समञ्जन् सद्यो जज्ञानो विहेमेद्धो अक्षदारोदसे भानुनाभात्यन्तः श्रीनामो दारो दरुणोरयेणां मानेषाणां प्रार्पण सोमगोपाः वसुः नः सहसो अप्सुराजा विभात्यग्र उषसामिधानः विश्वस्य केतुर्भुवनस्य गर्भोरोदसे अपृणा जायमानः वेलञ्चिदद्रेमभ्यनत्परायञ्जनाय दग्ने मयदञ्च पञ्च उषिक्वावको आरते स्वमेधामर्तेष्मग्निरमृतो निधाये हे अर्के धो ममारुषम्बरभ्रदुच्छुक्रेण शोचिषाद्यामिनक्षन् वृषाणो रुक्म उर्व्याव्यद्यो द्वर्मर्षमायुश्रियेरु च
प्राणः अग्निरमृतो अभवत्मयो भर्यदेन यौरजानयत्सुरेताः यस्ते अद्य कर्णवद्भद्रशोचे ओपन्दे वधृतवन्तमग्ने प्रचन्नाय प्रचरम्बस्यो अच्छाभिसुम्न देवभक्तयवेष्ठा आतं भजसोऽस्रवसेष्वग्न उग्ध उग्ध आभजषष्ट्यमाने प्रियसूर्ये प्रियो अग्नाभवात्युज्यातेन भिनददुज्जने त्वयेः स्वामग्ने यजमानो अनुद्योन् विश्वावसोदधिरे भार्याः त्वया सह द्रवेण मिच्छमाना प्रजङ्गोमं वमुषिजविवंवृः अस्ताव्यग्निर्नराग्शुषेवो वैश्वानर ऋषेभ्यः सोमा गोपाः अद्वेषेद्या वा पृथिवे हुवेम देवा दत्तरयमस्मै शुवेगम् सविधाग्निन्दो वस्यत घृतैर्बोधयता तिथिम् अस्मिन् हव्याजोतना उदुत्वा विश्वे देवा अग्निभरन्तु चित्तेभिः स नो भव शिवस्त्वग्ने सुप्रदेको विभावसः प्रेदग्ने ज्योतिष्पाण्याहि शिवेभिरर्चभिष्टाम् बृहद्भर्भाणुभिर्भासं माहिर्गसे तम्बा प्रजाः अक्रन्ददग्न्यस्तनयन्निवद्योक्षाभ तेरे हद्वेरुधस्वभञ्जन् सद्यो जज्ञानो विहेभ्यो अक्ष दारोदसे बालुनाभात्यन्तः प्रप्रायमग्निर्भारतस्य सन्देव्यत्सौर्यो नरोजाते बृहद्भाः अभियः पूर्वं प्रतानासुतस्थौ वेदाय देव्या अतिथे शिवोनाः आपोः देवे प्रतिगृह्णे तभस्मै तत्स्योन कृणुद्भग् स्वभावो लोके तस्मै नमन्ताञ्जनायत् स्वपत्नेर्मादेवा पुत्रं बिभ्रताप्स्वेनते अप्स्वग्नसदिष्टवसौषधिरनारुध्यसे गर्भे सञ्जायसे पुनः गर्भो अस्योषधीनां गर्भवनस्पतीनां गर्भो विश्वस्य भूतस्याग्ने गर्भो अपादसे प्रसद्य भस्मानायोनिमपश्च पृथिवीमग्ने सग्रसृज्य मातृभिक्त्वं ज्योतिष्मान् पुनरासदः पुनरासद्य सदनमपश्च पृथिवीमग्ने शेषे माधुर्यथोपस्थेन्तरस्याग् शिवतामः पुनरोर्जानिवर्तस्व पुनरग्न इषायुषा पुनर्नः पाह्यज्ञः सः सहरय्यानिवर्तस्वाग्नभिन्नस्वधारया विश्वप्स्न्याः विश्वतस्परे बोधा मे अस्य वचसोऽयवेष्टमग्निष्ठस्य प्रभृतस्य स्वधावः पीयादित्तो अनत्तो गृणाति वन्दारोष्टे तन्वं वन्दे अग्ने
सबोधिसूरिर्मघवावसोपते वसोदावन् योऽध्यस्मद्वेषाग्रस्य विश्वकर्मणे स्वाहा पुनस्त्वादित्या रुद्रावसावः समिन्धतां पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामाः स्वाहा अपे तवे च सर्पदातो यत्र स्थपुराणाय जनोतानाः अदाद्यमो वसानं पृथिव्या अक्रन्निमं पितरो लोकमस्मै संज्ञानमसि कामधरणं मयेत कामधरणं भूयात् अग्निर्भस्मास्यग्निः पुरेशमसि चितस्थपरिचित ऊर्ध्वचितश्रयध्वम् अयज्ञसो अग्निर्यस्मिन् सोममिन्द्रश्रुतं दधे जठरे वावशानः सहस्रयं वाजमत्यन्न सप्त्यग्सवान् संस्तो यसे जातवेदः अग्नेयत्ते दिवि वर्चः पृथिव्यां यदोषधे स्वप्स्वाय जत्र येनान्तरिक्षमुर्वा ततं धत्वेष सभानुरर्णवो नृचक्षाः अग्ने दिव अर्णमज्झा जिगास्यच्छा देवां ओजिषेधिज्ञाये यारोचने परस्तात् सूर्यश्च याश्चावस्तादुपतिष्ठन्त आपाः पुरेष्यासो अग्नयः प्रावणेभिः सजोषसः युषन्ताः यज्ञमद्रुहोणमिवा इषो महेः इलामग्नपुरुदग्गसग्गसनिङ्गोश्वश्वत्तमग्ग हवामानाय साधा श्यान्नसोनुस्तनयो विजावाग्न्यसाधे स्वमर्भोत्वस्मे अयन्ते यो नः ऋत्वयो यतो जातो अरोचथाः तञ्जानन्नग्न आरोहाधानो वर्धयारयम् यदासित्या देवतायाङ्गिरस्मद्धुमासेता परिचिदासितया देवतायाङ्गिरस्मद्धुमासेता लोकं प्रणच्छद्रं प्रणाथोऽसेदध्रुवा त्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन् योना अशेषदन् ता अस्य सोदादोहसः सोमग्श्रेणन्ति पृष्णायः जन्मन् देवानां विशस्त्रिष्मारोचने दिवः इन्द्रं विश्वा अवेवृधन् समुद्रव्याजसङ्गिराः रथेतामग्रथेनां वाजानाग सत्पातिं पतिं समेतग् सङ्कल्पेधाग् सम्प्रेयो रोचिष्णो सोमनस्य मानो एषमोर्जमभिसंवसानो संवामनाग्स्य संव्रता समोचित्तान्याकरम् अग्नेः पुरेष्याधिपा भवत्पन्न इषमोर्जय यजमानाय धेहे कुविदङ्गयवमं त्वायवञ्चिद्यथादां जानपूर्वं वियूया
इहेषां कृणहि भोजानानि ये बर्हिष नमा उक्तिर्न जग्मुः लोकं प्रणच्छिद्रं प्रणाथोऽसेदध्रुवा त्वं मित्रैतां त उघां परे दधाम्यभित्या येषामाभेदि लोकं प्रणच्छिद्रं प्रणाथोऽसेदध्रुवा त्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन् योना अशेषदन् ता अस्य सोददोहसः सोमग्श्रेणन्ति पृष्णायः जन्मन् देवानां विसस्पृष्पारोचने दिवः इन्द्रं विश्वा अविवृधन् समुद्रव्याजसङ्गिराः रथेतामज्ञारथेनां वाजानाज्ञासत्पातिं पतिम् समेतज्ञासङ्कल्पथाज्ञासम्प्रयोरोचेष्ट सोमनस्य मानो ऋषभोर्जमभिसंवसानो संवामनाज्ञसि संव्रता समोचित्तान्याकारम् अग्नेपुरेष्याधिपा भवत्वन्न ऋषभोर्जय यजमानाय धेषे अग्ने त्वं पुरेष्योरयिमान् पुष्टिमां असे शिवा कृत्वादिशः सर्वा स्वं योनिमिहासदः भवतन्नः समानसौ सचेतसा अरेपसौ मा यज्ञगाह्यज्ञासष्टं मा यज्ञपातिञ्जातवेदसौ शिवो भावतमद्यनाः मातेव पुत्रं पृथिवे पौरेष्यमग्निज्ञ स्वेयोना अभारुखा तां विश्वेर्देवैर्ऋतुभिः संविधान प्रजापतिर्विश्वकर्मा हिमुञ्चतु विष्णोः क्रमः असि अभिमातिहेत्यभिमातिः गायत्रं छन्दः एति रोह पृथिवीम् अनोवीति क्रमस्व निर्भक्त इति निः भक्तः सहायं विष्म विष्णोः क्रमः असि अभिषस्तिहेत्यभिषस्तिः त्रैष्टुभं छन्दः एति रोह अन्तरिक्षम् अनोवीति क्रमस्व निर्भक्त इति निः भक्तः सहायं विष्मः विष्णोः क्रमः असि अराति यतः हन्ता जागतं छन्दः एति रोह दिवम् अनोवीति क्रमस्व निर्भक्त इति निः भक्तः सहायं विष्मः विष्णोः क्रमः असि शत्रुयत इति शत्रुयतः हन्ता आनुष्टुभमित्यानुस्तुभं छन्दः एति रोह दिशः अनोवीति क्रमस्व निर्भक्त इति निः भक्तः सहायं विष्मः अक्रन्दत् अग्निः स्तनयन् इवाद्यौः क्षामरेरिहते वीरुधः समञ्जन्निति सम् अञ्जन् सद्यः जज्ञानः वीतिः ईं इद्धः अख्यत् एति रोदसी इति भानुना आभाति अन्तः अग्ने अभ्यावर्तिन्नित्यभि आवर्तिन् अभीति नः एति वर्तस्व आयुषा वर्चसा सन्या मेधया प्रजयेति प्राजया धनेन अग्ने अंगिरः शतं ते सन्तु आवृत इत्या आवृतः सहस्रं ते उपावृत इत्युपा आवृतः तासां पोषस्यापोषेण पुनः नः नष्टम् एति कृधि पुनः नः रयिम् एति कृधि पुनः ऊर्जा नीति वर्तस्व पुनः अग्ने ईशा आयुषा पुनः नः पाहि विश्वतः सहारय्या नीति वर्तस्व अग्ने पिन्वस्व धारया विश्वप्थ्नियेति विश्वाप्थ्निया विश्वतः परि उदिति उत्तममित्युत तमं वरुणापाशम् अस्मत् अवेति अधमं पीति मध्यमं श्रथाया अथ वयम् आदित्याव्रते तव अनागसः अदितये स्याम एति त्वा आहार्षम् अन्तः अभोः ध्रुवः तिष्ठ अविचाचलिरित्यविचाचलिः विशः त्वा सर्वा आह वाञ्छन्तु
अस्मिन् राष्ट्रम् अधीति श्रया अग्रे बृहन् उषसा ऊर्ध्वः अस्तात् निर्जग्मिवानिति निः जग्मिवान् तमसः ज्योतिषा एति अगात् अग्निः भानुना आरुषता स्वंग इति सु अंगः एति जातः विश्वा सद्मानि अप्राह सीदा त्वं मातुः अस्याः उपस्थ इत्युपस्थे विश्वानि अग्ने वयुनानि विद्वान् मा एना अर्चिषा मा तपसा अभीति शोषुचः अन्तः अस्या शुक्रज्योतिरिति शुक्रज्योतिः पीति भाहि अन्तः अग्ने रुचा त्वं उखायै सदने स्वे तस्याः त्वं हरसा तपन् जातवेद इति जातवेदः शिवः भवा शिवः भूत्वा मह्यम् अग्ने अथो इति सीदा शिवः त्वं शिवाः कृत्वा दिशः सर्वाः स्वां योनिम् इह एति असदः हगंसः शुचिषदिति शुचि सत् वसुः अन्तरिक्षसदित्यन्तरिक्षा सत् होता वेदिषदिति वेदी सत् अतिथिः दुरो न सदिति दुरो न सत् नृषदिति नृ सत् वरसदिति वर सत् ऋतसदित्यर्थ सत् व्योमसदिति व्योम सत् अब्जा इत्यपजाः गोजा इति गोजाः ऋतजा इत्यर्थजाः अद्रिजा इत्यद्रिजाः ऋतं बृहत् दिवः परीति प्रथमं यज्ञे अग्निः अस्मत् द्वितीयं परीति जातवेदा इति जाता वेदाः तृतीयम् अप्स्वित्यप्सु नृमना इति नृमनाः अजस्रम् इन्धानः एनं जरते स्वाधीरिति स्वाधीः विद्माते अग्ने त्रेधा त्रयाणि विद्माते सद्मा विभृतमिति विभृतम् पुरुत्रेति पुरुत्रा विद्माते नाम परमं गुहा यत् विद्मातम् उत्सं यतः आजगन्थेत्या आजगन्थ समुद्रे त्वा नृमणा इति नृमणाः अप्स्वित्यपुसु अन्तः नृचक्षा इति नृचक्षा ईधे दिवः अग्ने ऊधन् तृतीये त्वा रजसि तस्थिवागं संमृतस्य योनौ महिषाः अहिन्वन् अक्रन्दत् अग्निः स्तनयन् इव द्यौः क्षामारेरिहत् वीरुधः समञ्जन्निति सम् अञ्जन् सद्यः जज्ञानः वीतिः इम् इद्धः अक्षत् एति दसि इति भानुना भाति अन्तः उशिक पावकः अरतिः सुमेधा इति सुमेधाः मर्तेषु अग्निः अमृतः नीति धायि इयर्ति धूमम् अरुषं भरिभ्रत उदिति शुक्रेण शोचिषा आद्याम् इनक्षते विश्वस्य केतुः भुवनस्य गर्भः एति रोदसी इति अप्रनात् जायमानः वीडुं चित् अद्रिम् अभिनत् परायन्निति परायन् जनाः यत् अग्निम् अयजन्त पञ्चश्लीनाम् उदारः धरुणः रयीनां मनीषाणां प्रार्पण इति प्रार्पणः सोमगोपा इति सोमगोपाः वसोः सूनुः सहसः अप्स्वित्यपुसु राजा अवीति भाति अग्रे उषसाम् इधानः यः ते अद्य कृणवत् भद्रशोच इति भद्रशोचे अपूपं देव घृतवन्तमिति घृतवन्तम् अग्ने प्रेतीतं नया प्रतरामिति प्रातरां वस्यः अच्छा अभीति द्युम्नं देवभक्तमिति देवभक्तं यविष्ठ एति तं भजा सौष्ठवसेषु अग्ने उक्थ उक्थ इत्युक्थे उक्थे एति भजा शस्यमाने प्रियः सूर्ये प्रियः अग्ना भवति उदिति जातेन भिनदत् उदिति जनित्वैः त्वाम् अग्ने यजमानाः अन्विति द्यून् विश्वा वसूनि दधिरे भार्याणि त्वया सह द्रविणम् इच्छमानाः व्रजं गोमन्तमिति गोमन्तम् उषिजः वीति बभ्रुः दृशानः रुक्मः उर्व्या वीति अद्यौत् दुर्मर्षमिति दुहो मर्षम् आयुः श्रिये रुचानः
अग्निः अमृतः अभवत् वयोभिरिति वयःभिः यत् एनं द्यौः अजनयत् सुरेता इति सुरेताः अन्नपत इत्यन्नपते अन्नस्य नः देहि अनमीवस्य शुष्मिनः प्रेति प्रदातारमिति प्रदातारं तारिषः ऊर्जं नः देहि द्विपद इति द्विपदे चतुष्पद इति चतुःपदे उदिति ऊत्वा विश्वे देवाः अग्ने भरन्तो चित्तिभिरिति चित्तिभिः सह नः भवात् शिवतम इति शिवतमः सुप्रतीक इति सुप्रतीकः विभावसुरिति विभावसुः प्रेति इत अग्ने ज्योतिष्मान् याहि शिवेभिः अर्चिभिरित्यर्चिभिः त्वं बृहद्भिरिति बृहद्भिः भानुभिरिति भानुभिः भासन् माहिगंसिः तनुवा प्रजा इति प्राजाः समिधेति समिधा अग्निं दुवस्यत घृतैः बोधयत अतिथिम् एति अस्मिन् हव्या जुहोतना प्रप्रेति प्र अयम् अग्निः भरतस्य शृण्वे पीति यत् सूर्यः न रोचते बृहत् भाः अभीति यः पूर्वं पृतनासो तस्थौ दीदाय दैव्यः अतिथिः शिवः नः आपः देवीः प्रतीति गृह्णीत भस्म एतत् स्योने कृणुध्वं सुरभौ लोके तस्मै नमन्ता जनयः सुपत्नीरिति सुपत्नीः माता इव पुत्रं बिभृत स्विति एनम् अप्स्वित्यपुसु अग्ने सधिः तव सह ओषधीः अन्विति रुध्यसे गर्भे सन् जायसे पुनः गर्भः असि ओषधीनां गर्भः वनस्पतीनां गर्भः विश्वस्य भूतस्य अग्ने गर्भः अपाम् असि प्रसद्येति प्रसद्य भस्मना योनिम् अपः च पृथिवीम् अग्ने सगं सृज्येति संसृज्य मातृभिरिति मातृभिः त्वं ज्योतिष्मान् पुनः एति असदः पुनः आसद्येत्य असद्य सदनम् अपः च पृथिवीम् अग्ने शेषे मातुः यथा उपस्थ इत्युपस्थे अन्तः अस्यां शिवतम इति शिवतमः पुनः ऊर्जा नीति वर्तस्व पुनः अग्ने इषा आयुषा पुनः नः पाहि विश्वतः सहारय्या नीति वर्तस्व अग्ने पिन्वस्व धारया विश्वप्थ्नियेति विश्वाप्थ्निय विश्वतः परि पुनः त्वा आदित्याः रुद्राः वसवः समिति इन्धता पुनः ब्रह्माणः वसुनीथेति वसुनीथ यज्ञैः घृतेन त्वं तनुवः वर्धयस्व सत्याः सन्तो यजमानस्य कामाः बोधानः अस्या वचसः यविष्ठामगंहिष्ठस्य प्रभृतस्येति प्रभृतस्य स्वधाव इति स्वधावः पीयति त्वः अन्विति त्वः गृह्णाति वन्दारुः ते तनुवं वन्दे अग्ने सह बोधि सूरिः मघवेति मघ वसुदावेति वसुदावा वसुपतिरिति वसुपतिः युयोधि अस्मत् द्वेषागुंसि अपेति इतावीति च सर्पता अतः ये अत्र स्था पुराणाः ये च नूतनाः अदात् इदं यमः अवसानमित्यवसानम् पृथिव्याः अक्रन् इमं पितरः लोकम् अस्मै अग्नेः भस्म असि अग्नेः पुरीशम् असि संज्ञानमिति संज्ञानम् असि कामधरनमिति कामधरनं मयि ते कामधरनमिति कामधरनं भूयात् समिति याः वः प्रियाः तनुवः संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोवसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानागपग्यस्तपन्नभितपन् शोभन कल्याणः
పంకజముఖి ఓ వలరాయని తల్లి ఓ సుధాసైకత చాతురి జఘన చక్రిని ఓ అలమేలు మంగ నీవే కరుణిల్చి కావుమని వేట్కల నింద్ర పురంధ్రులందరూ పై కొని నీలతా ప్రతిమ ప్రస్తుతి సేతురు వెంకటేశ్వర అంగనకు నీవే అఖిల సామ్రాజ్యము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము కమలాల పానుపు కాంతకు నీ ఉరము ప్రమదపు నీ మనసు పాల జలధి కమలాల పానుపు కాంతకు నీ ఉరము ప్రమదపు నీ మనసు పాల జలధి అమరుని భుజాంతర అడ్డితే పొదరిల్లు రమణీయ హారాలు రతనాల మేడలు అమరుని భుజాంతర అడ్డితే పొదరిల్లు రమణీయ హారాలు రతనాల మేడలు అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము నిమ్మి అలమేల్ మంగ నీ కాగిలి పెండ్లి పీట చిమ్ముల చందన చర్చ శేషపాలు నిమ్మి అలమేల్ మంగ నీ కాగిలి పెండ్లి పీట చిమ్ముల చందన చర్చ శేషపాలు ఉమ్మడి మెడనోళ్ళు ఉయ్యాల సరపణులు పమ్మి శ్రీ వెంకటేశ నీ భావమే భాగము ఉమ్మడి మెడనోళ్ళు ఉయ్యాల సరపణులు పమ్మి శ్రీ వెంకటేశ నీ భావమే భాగము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము
भस्म असि अग्नेः पुरीशम् असि संज्ञानमिति संज्ञानम् असि कामधरनमिति कामधरनं मयि ते कामधरनमिति कामधरनं भूयात् समिति याः वः प्रियाः तनुवः समिति प्रिया हृदयानि वः आत्मा वः अस्तु संप्रिय इति संप्रियः संप्रिया इति संप्रियाः तनुवः मम अयं सः अग्निः यस्मिन् सोमम् इन्द्रः सुतं दधे जठरे वावशानः सहस्रियं वाजम् अत्यं न सप्तिं ससवानिति स सवान् सन् स्तूयसे जातवेद इति जातवेदः अग्ने दिवः अर्णम् अच्छा जिगासि अच्छा देवान् ऊचिषे धिष्णियाः ये याः परस्तात् रोचने सूर्यस्य याः च अवस्थात् उपतिष्ठन्त इत्युपतिष्ठन्ते आपः अग्ने यत् ते दिवि वर्चः पृथिव्यां यत् ओषधीषु अप्स्वित्यपुसु वा आयजत्र येन अन्तरिक्षम् उरु आततन्थेत्या आततन्थ त्वेषः सः भानुः अर्णवः नृचक्षा इति नृचक्षाः पुरीष्या सः अग्नयः प्रावणेभिरिति प्रावणेभिः सजोषस इति स जोषसः युषन्तां हव्यम् आहुतमित्याहुतम् अनमीवाः इषः महीः इडाम् अग्ने पुरुदगं समिति पुरोदगं सनिं गोः शश्वत्तममिति शश्वत्तमं हवमानाय साधा स्यात् नः सूनुः तनयः विजावेति विजाव अग्ने सा ते सुमतिरिति सुमतिः भूतो अस्मे इति अयं ते योनिः ऋत्विजः यतः जातः अरोचथाः तं जानन् अग्ने एति रोह अथ नः वर्धया रयिम् सप्तते सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ते सप्तयोनीरा प्रणस्व घृतेन स्वाहा विचक्रमे त्रेधानि दधे पदम् समोदमस्याद्गुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा कर्माणि पश्यत यतोः कृतानि पद्मसे इन्द्रस्य युध्यस्तथा स्वाहा तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिदेव चक्षुरागं स्वाहा तद्विप्रासो विपन्यवो जागृभागं तत्समिन्धते विष्णोर्यत्परमं पदं स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुर्प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा पूर्णाहुतोत्तमाञ्जुहोति
లైన్లో పోండి